नमस्ते स्तु श्रीपीठे सुरपूजिते शङ्खचक्रागतहस्ते महालक्ष्मी नमोस्तुते. ते नमस्ते गल्ढारूढे ढोला करे, सर्वपापा हरे देवे महालक्ष्मी नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टामयङ्करे सर्वदुःखा हरे देवी महालक्ष्मी नमोऽस्तु ते सिद्धिबुद्धि प्रदे देवि भुक्तिमुक्ते प्रदायिनी मन्त्रमुर्ते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवीम् आदिशक्ते महेश्वरे योगज्ञे योगसम्भूते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्मे महाराद्रे महाशक्ति महादरे महापाप महालक्ष्मी नमोऽस्तु ते पद्मासनस्तिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातः महालक्ष्मी नमोऽस्तु ते श्वेताम्बरवरे देवी नानालङ्कारभूषिः जगस्तुते जगन्मातः महालक्ष्मी नमोस्तुते, महालक्ष्मीष्टकं स्तोत्रं यः पटेद्भक्तिमानरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पटे नित्यम् महापाविनाशनं द्विकालं यः पटे नित्यं धनधान्यसमन्वितः त्रिकालं यः पटे नित्यं महाशत्रुविनाशनं महालक्ष्मैर्भवेन्नित्यं प्रसन्ना वरधाशुभा